सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। तृतीयं नेत्रम्। कदाचित् मानवानां वाणी नितरां कठोरा जाता। वाण्याः कठोरताकारणतः सर्वत्र कलहाः प्रवृद्धाः। कलहकारणतः देशे अशान्तिः वैरादयः चापि प्रवृद्धाः। वैरिणः प्राणहरणं कथम् इति चिन्तनं सर्वत्र दृष्टम्। एतं भावं परिवर्तयितुं राजा अपि अशक्नोत्। तस्य वाण्याम् अपि कठोरता उत्पन्ना आसीत्। अतः सोऽपि वैरग्रस्तः एव। प्रपञ्चस्य एतां दुरवस्थां दृष्ट्वा कश्चन साधुः नितरां खिन्नः। प्रपञ्चस्य हितं कामयमानः सः भगवतः समीपं गत्वा प्रार्थनां कृतवान्। भगवन्, प्रपञ्चस्य दुरवस्थायाः कारणम् एषा वाणी एव। जनाः स्ववाणीं परिष्कर्तुं नार्हन्ति। अतः जनेषु स्थितायाः वाक्शक्तेः लोपः एव वरम् इति। भगवान् अपि एतद् युक्तम् अमन्यत। अतः सः जनान् वाक्शक्तिहीनान् अकरोत्। तस्मात् जनाः परस्परसम्भाषणे निन्दने च असमर्थाः जाताः। किन्तु तेषाम् अन्तरङ्गे वैरं तु दृढतया आसीदेव। अतः ते दृष्टिशक्त्या एव कलहम् आरब्धवन्तः। तस्मात् साधुना यथा चिन्तितं तथा वैरस्य न्यूनता न जाता एव। एतस्मात् पुनरपि खिन्नः सः साधुः भगवतः समीपं गत्वा प्रार्थितवान्, देव, एतेषां नेत्रे अपि अपनेतव्ये, तदा एव प्रपञ्चे शान्तिः प्रतिष्ठापिता भवेत् इति। नेत्रयोः अपसारणं न युक्तं। दृष्टेः अभावे प्रपञ्चस्य प्रवर्तनम् एव न भवेत्। जीवनयात्रा स्थगिता भवेत्। तस्मात् दृष्टिशक्तेः अपहरणं न युक्तम्। एवं तर्हि भवान् मानवेभ्यः अन्यत् नेत्रं ददातु, येन ते हिताहितादिकम् अवगन्तुं शक्नुयुः। तादृशं नेत्रं मया एतावता दत्तम् अस्ति एव। दत्तमस्ति? तत् कथम्? क्व अस्ति तद्? भगवान् अवदत्, तदस्ति मानवानाम् अन्तः विवेकः इति तस्य नाम। तस्य अस्तित्वं मानवाः जानन्ति अपि, किन्तु दौर्भाग्यं नाम ते तस्य उपयोगं विरलतया एवं कुर्वन्ति। भवदुक्तं युक्तं। तादृशं विशिष्टं नेत्रं प्राप्य अपि मानवाः बहुधा अन्धवत् व्यवहरन्ति इति सविषादम् उक्तवान् साधुः।